एकसप्ततितमं दशकं 71 केशी तथा व्योमासुरवधम्। यत्नेषु सर्वेष्वपि नावकेशी केशी स भोजेशितुरिष्टबन्धुः त्वं सिन्धुजावाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः। गन्धर्वतामेष गतोऽपि रुक्षैर्नाथैः समुद्वेजित सर्वलोकः भवद्विलोकावधिगोपवाटीं प्रमर्द्य पापः पुनरापतत्वाम्। तार्क्ष्याभिताङ्घ्रेस्तव तार्क्ष्य एषः चिक्षेपवक्षो भुवि नाम पादम् भृगोः पदाघातकथां निशम्य स्वेनापि शक्यं तदितीव मोहात्। प्रवञ्चयन्नस्य खुराञ्चलं द्राक् अमुञ्च चिक्षेपिथ दूरदूरम् सम्मूर्छितोऽपि ह्यतिमूर्छितेन क्रोधोष्मना खादितुमादृतस्त्वाम्। त्वं वाहदण्डे कृतधीश्च वाहा दण्डं न्यधास्तस्य मुखे तदानीं तद्वृद्धिरुद्धश्वसनो गतासुः सप्ती भवन्नप्ययमैक्यमागात्। आलम्भमात्रेण पशोऽसुराणां प्रस्तादकेनोत्न इवाश्वमेधे कृते त्वया हर्षवशात् सुरेन्द्राः त्वां तुष्टुवुः केशवनामधेयम्। कंसाय ते शौरिसुतत्वमुक्त्वा तं तद्वधोत्कं प्रतिरुध्य वाचा प्राप्तेन केशिक्षपणावसाने श्रीनारदेन त्वमभिष्टुतो भूः। कदापि गोपैः सह काननान्ते नीलायनक्रीडनलोलुपं त्वां मयात्मजः प्राप दुरन्तमायो व्योमाभिदो व्योमचरोपरोधी। सचोरपालायितवल्लवेषु चोरायितो गोपशिशून् पशूंश्च गुहासु कृत्वा बिदधे शिलाभिः त्वया च बुद्ध्वा परिमर्दितोऽभूत्। एवं विधैश्चाद्भुतकेलिभेदैः आनन्दमूर्च्छामतुलां व्रजस्य पदे पदे नूतनयन्न सीमां परात्मरूपिन् पवनेश पायाः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा। श्री गुरुवायूरप्पा शरणं श्री हरये नमः।